ॐ ऐं ह्रीं श्रीं नमो भगवते नारायण सकल जगदुत्पत्तिस्थितिलयकारणाय अमिततेजसे अतुलबलपराक्रमाय महाविभूतिपतये ह्रीं ह्रीं ह्रैं ह्रैं ह्रः सकलनिगमोगचरगुणगुणाय महासाम्राज्यविभूतिविभूषिताय ध्वजात्रपत्रचामरव्यजनकुण्डलकरकटिसूत्राङ्गादिहार वनमलयमणिनुपूराद्यनेकमणिभूषणभूषिताय सहस्रशिरसे सहस्राक्षाय सहस्रभुजाय सहस्रपादाय शङ्खचक्रगदापद्मधराय शारङ्धर शरणन्दक खड्गचर्मखेटकपरशुपाश हलमुसलतोमरभुषण्डीपाशाङ्कुश कुन्तशतघ्नि परशुवराभयविभूषितभुजसहस्राय बलिरञ्जितब्रह्माण्डमण्डलाय अनन्तनागेन्द्रसिंहासनाधिष्ठिताय सनकाद्यनेकमुनिगणसिद्धीचारणविद्याधरकिन्नरगन्धर्व यक्षरक्षोरगणिवार्णानस्वर्गितगुणवर्णनाय सकलजगद्भयङ्कराय भूतप्रेतपिशाच यक्षराक्षसडाकिनी शाकिनी वेतालमारीच ब्रह्मराक्षस कूष्माण्डवैनायकमातृगणा नृणमथय मथय क्षयं कुरु कुरु कुष्ठदुष्टज्वर दाहापस्मारी प्रमेहविस्फोटय ब्रह्मापस्मारादि सर्वराजरोगान् विहुंसनाय महाभयं कुरु कुरु मम शत्रुनुच्चाटय व्याधिभयं शमय शमय चौरभयं नाशय नाशय महास्त्राणि स्तम्भय स्तम्भय मम दुष्टग्रहान् भीषय भीषय मम द्वेषकरान् मोहय मोहय स्तम्भय स्तम्भय कम्पय कम्पय पातय पातय बन्धय बन्धय भूतग्रहान् बन्धय बन्धय बालग्रहान् शमय शमय यक्षपक्षज्वालात् मोहार्ग्रहान् ज्वल ज्वल प्रज्वल प्रज्वल मथ मथ पच पच दह दह उन्मथयोन्मथय मम शत्रून् विनाशय विनाशय त्रोटय त्रोटय निगडपाशनादिमोचय मोचय वद्यव्यासुपर्णनागपर्वतपर्जन्यादिदुष्टशस्त्रास्त्रजन्नबन्धनानि शमय शमय शत्रुकृतमहापीडां शमय शमय दुष्टरोगपीडां शमय शमय दुष्कृतपीडां शमय शमय भूतप्रेतपिशाचादिपीडां शमय शमय दुष्कर्मजन्यनरकभयात् महामुमोद्धारय मां सञ्जीवय सञ्जीवय महामृत्युभ्यां मां मोचय मोचय। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः खं खां खें फट् हुं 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 फट् फट् ठः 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 ह्रीं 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 हुं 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 एहि एहि ज्वल ज्वल प्रज्वल प्रज्वल हुं फट् स्वाहा। ॐ नमो नारायणाय नमस्ते नमस्ते नमस्ते। देवी उवाच इत्येतत्परमं गुह्यं मस्त्रं नारायणात्मकं त्वमेव संयतो भूत्वा धारयस्व निरन्तरं। महाभये महोत्पाते महाशत्रुसमागमे ऋणे दुर्गे विवादे च पाते चौराग्निजे भये विषसर्पभये घोरे मारीराजभये तथा स्मरन्मन्त्रराजस्य भयं सर्वं निवर्तते। एकवारं पठेद्यो वै व्याधिभूतादिनाशनम् एकवारं पठेद्यो वै दशविद्याफलं लभेत्। शतावर्तनमात्रेण सर्वशत्रुक्षयो भवेत्। सहस्रावर्तनेनैव गृहपीडा निवर्तते। आयुतावर्तनेनैव राजलक्ष्मी स्थिरा भव। पञ्चविंशत्सहस्रेण पञ्चतत्त्वाधिपो भवेत्। लक्ष्मीवर्तनमात्रेण लक्ष्मीपतिसम्भवेत्। नदीतीरे पर्वताग्रे पिप्पलाग्रे शुभालये गोष्ठे वृन्दावने रम्ये पठमन्त्रनमुत्तमम्। त्रिलोहवेवेष्टितं चैत धारयेद् दक्षिणे करे सङ्ग्रामे शस्त्रसम्पाते शस्त्रधारानिबन्धनं। त्वमपि श्रद्धया मन्त्रं धारयस्त्व निरन्तरं। सुराराजर्जयश्च भविष्यति न संशयः। तव स्नेहान्मयाख्यातं मन्त्रराजनमुत्तमं। गोपायस्त्वप्रयत्नेन गुह्याद्गुह्यतरं परं। सुशिष्याय प्रदातव्यं महाविद्याप्रजापिने। ॐ ऐं ह्रीं श्रीं नमो भगवते नारायण सकल जगदुत्पत्ति स्थितिलयकारणाय अमिततेजसे अतुलबलपराक्रमाय महाविभूतिपतये ह्रीं ह्रीं ह्रैं ह्रैं ह्रः सकलनिगमोगचर गुणगुणाय महासाम्राज्यविभूति विभूषिताय ध्वजात्रपत्रचामरव्यजनकुण्डलकरकटिसूत्राङ्गादिहार वनमलयमणिनुपूराद्यनेकमणिभूषणभूषिताय सहस्रशिरसे सहस्राक्षाय सहस्रभुजाय सहस्रपादाय शङ्खचक्रगदापद्मधराय शारङ्धर शरणन्दक खड्गचर्मखेटकपरशुपाश हलमुसलतोमरभुषण्डीपाशाङ्कुश कुन्तशतघ्नि परशुवराभयविभूषितभुजसहस्राय बलिरञ्जितब्रह्माण्डमण्डलाय अनन्तनागेन्द्रसिंहासनाधिष्ठिताय सनकाद्यनेकमुनिगणसिद्धीचारणविद्याधरकिन्नरगन्धर्व यक्षरक्षोरगणिवार्णानस्वर्गितगुणवर्णनाय सकलजगद्भयङ्कराय भूतप्रेतपिशाच यक्षराक्षसडाकिनी शाकिनी वेतालमारीच ब्रह्मराक्षस कूष्माण्डवैनायकमातृगणा नृणमथय मथय क्षयं कुरु कुरु। कुष्ठ दुष्ट ज्वर दाहापस्मारी प्रमेह विस्फोटय ब्रह्मापस्मारादि सर्वराजरोगान् विहुंसनाय महाभयं कुरु कुरु। मम शत्रुनुच्चाटय व्याधिभयं शमय शमय चौरभयं नाशय नाशय महास्त्राणि स्तम्भय स्तम्भय मम दुष्टग्रहान् भीषय भीषय मम द्वेषकरान् मोहय मोहय स्तम्भय स्तम्भय कम्पय कम्पय पातय पातय बन्धय बन्धय भूतग्रहान् बन्धय बन्धय बालग्रहान् शमय शमय यक्षपक्षज्वालात् मोहार्ग्रहान् ज्वल ज्वल प्रज्वल प्रज्वल मथ मथ पच पच दह दह उन्मथयोन्मथय मम शत्रून् विनाशय विनाशय त्रोटय त्रोटय निगडपाशनादिमोचय मोचय वद्यव्यासुपर्णनागपर्वतपर्जन्यादिदुष्टशस्त्रास्त्रजन्नबन्धनानि शमय शमय शत्रुकृतमहापीडां शमय शमय दुष्टरोगपीडां शमय शमय दुष्कृतपीडां शमय शमय भूतप्रेतपिशाचादिपीडां शमय शमय दुष्कर्मजन्यनरकभयात् महामुमोद्धारय मां सञ्जीवय सञ्जीवय महामृत्युभ्यां मां मोचय मोचय। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः खं खां खें फट् हुं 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 फट् फट् ठः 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 ह्रीं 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 हुं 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 एहि एहि ज्वल ज्वल प्रज्वल प्रज्वल हुं फट् स्वाहा। ॐ नमो नारायणाय नमस्ते नमस्ते नमस्ते। देवी वाच। इत्येतत्परमं गुह्यं मस्त्रं नारायणात्मकं। त्वमेव संयतो भूत्वा धारयस्व निरन्तरं। महाभये महोत्पाते महाशत्रुसमागमे ऋणे दुर्गे विवादे च पाते चौराग्निजे भये विषसर्पभये घोरे मारीराजभये तथा स्मरन्मन्त्रराजस्य भयं सर्वं निवर्तते। एकवारं पठेद्यो वै व्याधिभूतादिनाशनम्। एकवारं पठेद्यो वै दशविद्याफलं लभेत्। शतावर्तनमात्रेण सर्वशत्रुक्षयो भवेत्। सहस्रावर्तनेनैव गृहपीडा निवर्तते। आयुतावर्तनेनैव राजलक्ष्मी स्थिरा भव। पञ्चविंशतिसहस्रेण पञ्चतत्त्वाधिपो भवेत्। लक्ष्मीवर्तनमात्रेण लक्ष्मीपतिसम्भवेत्। नदीतीरे पर्वताग्रे पिप्पलाग्रे शुभालये गोष्ठे वृन्दावने रम्ये पठमन्त्रनमुत्तमम्। त्रिलोहवेवेष्टितं चैत धारयेद् दक्षिणे करे। सङ्ग्रामे शस्त्रसम्पाते शस्त्रधारानिबन्धनं। त्वमपि श्रद्धया मन्त्रं धारयस्त्व निरन्तरं। सुराराजर्जयश्च भविष्यति न संशयः। तव स्नेहान्मयाख्यातं मन्त्रराजनमुत्तमं। गोपायस्त्वप्रयत्नेन गुह्याद्गुह्यतरं परं। सुशिष्याय प्रदातव्यं महाविद्याप्रजापिने। ॐ ऐं ह्रीं श्रीं नमो भगवते नारायण सकल जगदुत्पत्ति स्थितिलयकारणाय अमिततेजसे अतुलबलपराक्रमाय महाविभूतिपतये ह्रीं ह्रीं ह्रैं ह्रैं ह्रः सकलनिगमोगचर गुणगुणाय महासाम्राज्यविभूति विभूषिताय ध्वजात्रपत्रचामरव्यजनकुण्डलकरकटिसूत्राङ्गादिहार वनमलयमणिनुपूराद्यनेकमणिभूषणभूषिताय सहस्रशिरसे सहस्राक्षाय सहस्रभुजाय सहस्रपादाय शङ्खचक्रगदापद्मधराय शारङ्धर शरणन्दक खड्गचर्मखेटकपरशुपाश हलमुसलतोमरभुषण्डीपाशाङ्कुश कुन्तशतघ्नि परशुवराभयविभूषितभुजसहस्राय बलिरञ्जितब्रह्माण्डमण्डलाय अनन्तनागेन्द्रसिंहासनाधिष्ठिताय सनकाद्यनेकमुनिगणसिद्धीचारणविद्याधरकिन्नरगन्धर्व यक्षरक्षोरगणिवार्णानस्वर्गितगुणवर्णनाय सकलजगद्भयङ्कराय भूतप्रेतपिशाच यक्षराक्षस डाकिनी शाकिनी वेतालमारीच ब्रह्मराक्षस कूष्माण्डवैनायकमातृगणा नृणमथय मथय क्षयं कुरु कुरु कुष्ठदुष्टज्वर दाहापस्मारी प्रमेहविस्फोटय ब्रह्मापस्मारादि सर्वराजरोगान् विहुंसनाय महाभयं कुरु कुरु मम शत्रुनुच्चाटय व्याधिभयं शमय शमय चौरभयं नाशय नाशय महास्त्राणि स्तम्भय स्तम्भय मम दुष्टग्रहान् भीषय भीषय मम द्वेषकरान् मोहय मोहय स्तम्भय स्तम्भय कम्पय कम्पय पातय पातय बन्धय बन्धय भूतग्रहान् बन्धय बन्धय बालग्रहान् शमय शमय यक्षपक्षज्वालात् मोहार्ग्रहान् ज्वल ज्वल प्रज्वल प्रज्वल मथ मथ पच पच दह दह उन्मथयोन्मथय मम शत्रून् विनाशय विनाशय त्रोटय त्रोटय निगडपाशनादिमोचय मोचय वद्यव्यासुपर्णनागपर्वतपर्जन्यादिदुष्टशस्त्रास्त्रजन्नबन्धनानि। शमय शमय शत्रुकृतमहापीडां शमय शमय दुष्टरोगपीडां शमय शमय दुष्कृतपीडां शमय शमय भूतप्रेतपिशाचादिपीडां शमय शमय दुष्कर्मजन्यनरकभयात् महामुमोद्धारय मां सञ्जीवय सञ्जीवय महामृत्युभ्यां मां मोचय मोचय। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः खं खां खें फट् हुं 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 फट् फट् ठः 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 ह्रीं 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 हुं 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 एहि एहि ज्वल ज्वल प्रज्वल प्रज्वल हुं फट् स्वाहा। ॐ नमो नारायणाय नमस्ते नमस्ते नमस्ते। देव्युवाच इत्येतत्परमं गुह्यं मस्त्रं नारायणात्मकं त्वमेव संयतो भूत्वा धारयस्व निरन्तरं। महाभये महोत्पाते महाशत्रुसमागमे ऋणे दुर्गे विवादे च पाते चौराग्निजे भये विषसर्पभये घोरे मारीराजभये तथा स्मरन्मन्त्रराजस्य भयं सर्वं निवर्तते। एकवारं पठेद्यो वै व्याधिभूतादिनाशनम् एकवारं पठेद्यो वै दशविद्याफलं लभेत्। शतावर्तनमात्रेण सर्वशत्रुक्षयो भवेत्। सहस्रावर्तनेनैव गृहपीडा निवर्तते। आयुतावर्तनेनैव राजलक्ष्मी स्थिरा भव। पञ्चविंशतिसहस्रेण पञ्चतत्त्वाधिपो भवेत्। लक्ष्मीवर्तनमात्रेण लक्ष्मीपतिसम्भवेत्। नदीतीरे पर्वताग्रे पिप्पलाग्रे शुभालये गोष्ठे वृन्दावने रम्ये पठमन्त्रनमुत्तमम्। त्रिलोहवेवेष्टितं चैत धारयेद् दक्षिणे करे। सङ्ग्रामे शस्त्रसम्पाते शस्त्रधारानिबन्धनं त्वमपि श्रद्धया मन्त्रं धारयस्त्व निरन्तरं। सुराराजर्जयश्च भविष्यति न संशयः। तव स्नेहान्मयाख्यातं मन्त्रराजनमुत्तमं। गोपायस्त्वप्रयत्नेन गुह्याद्गुह्यतरं परं। सुशिष्याय प्रदातव्यं महाविद्याप्रजापिने। ॐ ऐं ह्रीं श्रीं नमो भगवते नारायण सकल जगदुत्पत्ति स्थितिलयकारणाय अमिततेजसे अतुलबलपराक्रमाय महाविभूतिपतये ह्रीं ह्रीं ह्रैं ह्रैं ह्रः सकलनिगमोगचर गुणगुणाय महासाम्राज्यविभूति विभूषिताय ध्वजात्रपत्रचामरव्यजनकुण्डलकरकटिसूत्राङ्गादिहार वनमलयमणिनुपूराद्यनेकमणिभूषणभूषिताय सहस्रशिरसे सहस्राक्षाय सहस्रभुजाय सहस्रपादाय शङ्खचक्रगदापद्मधराय शारङ्धर शरणन्दक खड्गचर्मखेटकपरशुपाश हलमुसलतोमरभुषण्डीपाशाङ्कुश कुन्तशतघ्नि परशुवराभयविभूषितभुजसहस्राय बलिरञ्जितब्रह्माण्डमण्डलाय अनन्तनागेन्द्रसिंहासनाधिष्ठिताय सनकाद्यनेकमुनिगणसिद्धीचारणविद्याधरकिन्नरगन्धर्व यक्षरक्षोरगणिवार्णार्णस्वर्गितगुणवर्णनाय सकलजगद्भयङ्कराय भूतप्रेतपिशाच यक्षराक्षसडाकिनी शाकिनी वेतालमारीच ब्रह्मराक्षस कूष्माण्डवैनायकमातृगणा नृणमथय मथय क्षयं कुरु कुरु। कुष्ठदुष्टज्वर दाहापस्मारी प्रमेहविस्फोटय ब्रह्मापस्मारादि सर्वराजरोगान् विहुंसनाय महाभयं कुरु कुरु। मम शत्रुनुच्चाटय नुच्चाटय। व्याधिभयं शमय शमय चौरभयं नाशय नाशय महास्त्राणि स्तम्भय स्तम्भय मम दुष्टग्रहान् भीषय भीषय मम द्वेषकरान् मोहय मोहय स्तम्भय स्तम्भय कम्पय कम्पय पातय पातय बन्धय बन्धय भूतग्रहान् बन्धय बन्धय बालग्रहान् शमय शमय यक्षपक्षज्वालात् मोहार्ग्रहान् ज्वल ज्वल प्रज्वल प्रज्वल मथ मथ पच पच दह दह उन्मथयोन्मथय मम शत्रून् विनाशय विनाशय त्रोटय त्रोटय निगडपाशनादिमोचय मोचय वद्यव्यासुपर्णनागपर्वतपर्जन्यादिदुष्टशस्त्रास्त्रजन्नबन्धनानि शमय शमय शत्रुकृतमहापीडां शमय शमय दुष्टरोगपीडां शमय शमय दुष्कृतपीडां शमय शमय भूतप्रेतपिशाचादिपीडां शमय शमय दुष्कर्मजन्यनरकभयात् महामुमोद्धारय मां सञ्जीवय सञ्जीवय महामृत्युभ्यां मां मोचय मोचय। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः खं खां खें फट् हुं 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 फट् फट् ठः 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 ह्रीं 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 हुं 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 एहि एहि ज्वल ज्वल प्रज्वल प्रज्वल हुं फट् स्वाहा। ॐ नमो नारायणाय नमस्ते नमस्ते नमस्ते। देव्युवाच इत्येतत्परमं गुह्यं मस्त्रं नारायणात्मकं त्वमेव संयतो भूत्वा धारयस्व निरन्तरं महाभये महोत्पाते महाशत्रुसमागमे मृणे दुर्गे विवादे च पाते चौराग्निजे भये विषसर्पभये घोरे मारीराजभये तथा स्मरन्मन्त्रराजस्य भयं सर्वं निवर्तते। एकवारं पठेद्यो वै व्याधिभूतादिनाशनम् एकवारं पठेद्यो वै दशविद्याफलं लभेत् शतावर्तनमात्रेण सर्वशत्रुक्षयो भवेत् सहस्रावर्तनेनैव गृहपीडा निवर्तते आयुतावर्तनेनैव राजलक्ष्मी स्थिरा भव पञ्चविंशतिसहस्रेण पञ्चतत्त्वाधिपो भवेत् लक्ष्मीवर्तनमात्रेण लक्ष्मीपतिसम्भवेत् नदीतीरे पर्वताग्रे पिप्पलाग्रे शुभालये गोष्ठे वृन्दावने रम्ये पठमन्त्रनमुत्तमम्। त्रिलोहवे वेष्टितं चैत धारयेद् दक्षिणे करे सङ्ग्रामे शस्त्रसम्पाते शस्त्रधारानिबन्धनं त्वमपि श्रद्धया मन्त्रं धारयस्त्व निरन्तरं सुराराजर्जयश्च भविष्यति न संशयः तव स्नेहान्मयाख्यातं मन्त्रराजनमुत्तमं गोपायस्त्वप्रयत्नेन गुह्याद्गुह्यतरं परं सुशिष्याय प्रदातव्यं महाविद्याप्रजापिने। ॐ ऐं ह्रीं श्रीं नमो भगवते नारायण सकल जगदुत्पत्ति स्थितिलयकारणाय अमिततेजसे अतुलबलपराक्रमाय महाविभूतिपतये ह्रीं ह्रीं ह्रैं ह्रैं ह्रः सकलनिगमोगचर गुणगुणाय महासाम्राज्यविभूति विभूषिताय ध्वजात्रपत्रचामरव्यजनकुण्डलकरकटिसूत्राङ्गादिहार वनमलयमणिनुपूराद्यनेकमणिभूषणभूषिताय सहस्रशिरसे सहस्राक्षाय सहस्रभुजाय सहस्रपादाय शङ्खचक्रगदापद्मधराय शारङ्धर शरणन्दक खड्गचर्मखेटकपरशुपाश हलमुसलतोमरभुषण्डीपाशाङ्कुश कुन्तशतघ्नि परशुवराभयविभूषितभुजसहस्राय बलिरञ्जितब्रह्माण्डमण्डलाय। अनन्तरनागेन्द्रसिंहासनाधिष्ठिताय सनकाद्यनेकमुनिगणसिद्धीचारणविद्याधरकिन्नरगन्धर्व यक्षरक्षोरगणिवार्णानस्वर्गितगुणवर्णनाय सकलजगद्भयङ्कराय भूतप्रेतपिशाच यक्षराक्षसडाकिनी शाकिनी वेतालमारीच ब्रह्मराक्षस कूष्माण्डवैनायकमातृगणा नृणमथय मथय क्षयं कुरु कुरु। कुष्ठ दुष्ट ज्वर दाहापस्मारी प्रमेह विस्फोटय ब्रह्मापस्मारादि सर्वराजरोगान् विहुंसनाय महाभयं कुरु कुरु। मम शत्रुनुच्चाटय व्याधिभयं शमय शमय चौरभयं नाशय नाशय महास्त्राणि स्तम्भय स्तम्भय मम दुष्टग्रहान् भीषय भीषय मम द्वेषकरान् मोहय मोहय स्तम्भय स्तम्भय कम्पय कम्पय पातय पातय बन्धय बन्धय भूतग्रहान् बन्धय बन्धय बालग्रहान् शमय शमय यक्षपक्षज्वालात् मोहार्ग्रहान् ज्वल ज्वल प्रज्वल प्रज्वल मथ मथ पच पच दह दह उन्मथयोन्मथय मम शत्रून् विनाशय विनाशय त्रोटय त्रोटय निगडपाशनादिमोचय मोचय वद्यव्यासुपर्णनागपर्वतपर्जन्यादिदुष्टशस्त्रास्त्रजन्नबन्धनानि शमय शमय शत्रुकृतमहापीडां शमय शमय दुष्टरोगपीडां शमय शमय दुष्कृतपीडां शमय शमय भूतप्रेतपिशाचादिपीडां शमय शमय दुष्कर्मजन्यनरकभयात् महामुमोद्धारय मां सञ्जीवय सञ्जीवय महामृत्युभ्यां मां मोचय मोचय। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः खं खां खें फट् हुं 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 फट् फट् ठः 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 ह्रीं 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 हुं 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 एहि एहि ज्वल ज्वल प्रज्वल प्रज्वल हुं फट् स्वाहा। ॐ नमो नारायणाय नमस्ते नमस्ते नमस्ते। देव्युवाच इत्येतत्परमं गुह्यं मस्त्रं नारायणात्मकं त्वमेव संयतो भूत्वा धारयस्व निरन्तरं। महाभये महोत्पाते महाशत्रुसमागमे ऋणे दुर्गे विवादे च पाते चौराग्निजे भये विषसर्पभये घोरे मारीराजभये तथा स्मरन्मन्त्रराजस्य भयं सर्वं निवर्तते। एकवारं पठेद्यो वै व्याधिभूतादिनाशनम् एकवारं पठेद्यो वै दशविद्याफलं लभेत्। शतावर्तनमात्रेण सर्वशत्रुक्षयो भवेत्। सहस्रावर्तनेनैव गृहपीडा निवर्तते। आयुतावर्तनेनैव राजलक्ष्मी स्थिरा भव। पञ्चविंशतिसहस्रेण पञ्चतत्त्वाधिपो भवेत्। लक्ष्मीवर्तनमात्रेण लक्ष्मीपतिसम्भवेत्। नदीतीरे पर्वताग्रे पिप्पलाग्रे शुभालये गोष्ठे वृन्दावने रम्ये पठमन्त्रनमुत्तमम्। त्रिलोहवेवेष्टितं चैत धारयेद् दक्षिणे करे। सङ्ग्रामे शस्त्रसम्पाते शस्त्रधारानिबन्धनं त्वमपि श्रद्धया मन्त्रं धारयस्त्व निरन्तरं। सुराराजर्जयश्च भविष्यति न संशयः। तव स्नेहान्मयाख्यातं मन्त्रराजनमुत्तमं। गोपायस्त्वप्रयत्नेन गुह्याद्गुह्यतरं परं। सुशिष्याय प्रदातव्यं महाविद्याप्रजापिने। ॐ ऐं ह्रीं श्रीं नमो भगवते नारायण सकल जगदुत्पत्ति स्थितिलयकारणाय अमिततेजसे अतुलबलपराक्रमाय महाविभूतिपतये ह्रीं ह्रीं ह्रैं ह्रैं ह्रः। सकलनिगमोगचर गुणगुणाय महासाम्राज्यविभूतिविभूषिताय ध्वजात्रपत्रचामरव्यजनकुण्डलकरकटिसूत्राङ्गादिहार वनमलयमणिनुपूराद्यनेकमणिभूषणभूषिताय सहस्रशिरसे सहस्राक्षाय सहस्रभुजाय सहस्रपादाय शङ्खचक्रगदापद्मधराय शारङ्धर शरणन्दक खड्गचर्मखेटकपरशुपाश हलमुसलतोमरभुषण्डीपाशाङ्कुश कुन्तशतघ्नि परशुवराभयविभूषितभुजसहस्राय बलिरञ्जितब्रह्माण्डमण्डलाय अनन्तनागेन्द्रसिंहासनाधिष्ठिताय सनकाद्यनेकमुनिगणसिद्धीचारणविद्याधरकिन्नरगन्धर्व यक्षरक्षोरगणिवार्णानस्वर्गितगुणवर्णनाय सकलजगद्भयङ्कराय भूतप्रेतपिशाच यक्षराक्षसडाकिनी शाकिनी वेतालमारीच ब्रह्मराक्षस कूष्माण्डवैनायकमातृगणा नृणमथय मथय क्षयं कुरु कुरु कुष्ठदुष्टज्वर दाहापस्मारी प्रमेहविस्फोटय ब्रह्मापस्मारादि सर्वराजरोगान् विहुंसनाय महाभयं कुरु कुरु मम शत्रुनुच्चाटय व्याधिभयं शमय शमय चौरभयं नाशय नाशय महास्त्राणि स्तम्भय स्तम्भय मम दुष्टग्रहान् भीषय भीषय मम द्वेषकरान् मोहय मोहय स्तम्भय स्तम्भय कम्पय कम्पय पातय पातय बन्धय बन्धय भूतग्रहान् बन्धय बन्धय बालग्रहान् शमय शमय यक्षपक्षज्वालात् मोहार्ग्रहान् ज्वल ज्वल प्रज्वल प्रज्वल मथ मथ पच पच दह दह उन्मथयोन्मथय मम शत्रून् विनाशय विनाशय त्रोटय त्रोटय निगडपाशनादिमोचय मोचय वद्यव्यासुपर्णनागपर्वतपर्जन्यादिदुष्टशस्त्रास्त्रजन्नबन्धनानि शमय शमय शत्रुकृतमहापीडां शमय शमय दुष्टरोगपीडां शमय शमय दुष्कृतपीडां शमय शमय भूतप्रेतपिशाचादिपीडां शमय शमय दुष्कर्मजन्यनरकभयात् महामुमोद्धारय मां सञ्जीवय सञ्जीवय महामृत्युभ्यां मां मोचय मोचय। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः खं खां खें फट् हुं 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 फट् फट् ठः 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 ह्रीं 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 हुं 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 एहि एहि ज्वल ज्वल प्रज्वल प्रज्वल हुं फट् स्वाहा। ॐ नमो नारायणाय नमस्ते नमस्ते नमस्ते। देवी उवाच इत्येतत्परमं गुह्यं मस्त्रं नारायणात्मकं त्वमेव संयतो भूत्वा धारयस्व निरन्तरं। महाभये महोत्पाते महाशत्रुसमागमे ऋणे दुर्गे विवादे च पाते चौराग्निजे भये विषसर्पभये घोरे मारीराजभये तथा स्मरन्मन्त्रराजस्य भयं सर्वं निवर्तते। एकवारं पठेद्यो वै व्याधिभूतादिनाशनम् एकवारं पठेद्यो वै दशविद्याफलं लभेत्। शतावर्तनमात्रेण सर्वशत्रुक्षयो भवेत्। सहस्रावर्तनेनैव गृहपीडा निवर्तते। आयुतावर्तनेनैव राजलक्ष्मी स्थिरा भव। पञ्चविंशतिसहस्रेण पञ्चतत्त्वाधिपो भवेत्। लक्ष्मीवर्तनमात्रेण लक्ष्मीपतिसम्भवेत्। नदीतीरे पर्वताग्रे पिप्पलाग्रे शुभालये गोष्ठे वृन्दावने रम्ये पठमन्त्रनमुत्तमम्। त्रिलोहवेवेष्टितं चैत धारयेद्दक्षिणे करे। सङ्ग्रामे शस्त्रसम्पाते शस्त्रधारानिबन्धनं त्वमपि श्रद्धया मन्त्रं धारयस्त्व निरन्तरं। सुराराजर्जयश्च भविष्यति न संशयः। तव स्नेहान्मयाख्यातं मन्त्रराजानमुत्तमं। गोपायस्त्वप्रयत्नेन गुह्याद्गुह्यतरं परं। सुशिष्याय प्रदातव्यं महाविद्याप्रजापिने।